त्वमेव सृष्टवान् सर्वान् दत्तात्रेयदयानिधे वयं दीनतराः पुत्राः तवाकल्पास्वरक्षणे जयतु जयतु दत्तो देवसङ्घाभिपूज्यो जयतु जयतु भद्रो भद्रदो भावुकेभ्यः जयतु जयतु नित्यो निर्मलज्ञानवेद्यो जयतु जयतु सत्यः सत्यसन्धो नवद्यः यद्यहं तव पुत्रस्यां पिता माता त्वमेव मे दयास्तन्यामृतेनासु मातस्त्वम् अभिषिञ्च माम् ईशाभिन्ननिमित्तोपादानत्वात् स्रष्टुरस्य ते जगद्योने सुतो नाहं दत्तमां परिपाह्यतः तव वत्सस्य मे वाक्यं सूक्तं वा सूक्तमप्यहो क्षन्तव्यं मे पराधश्च त्वत्तोऽन्या